अत्र दृश्यते न सम्यक् प्रकारेण वयं किं किं पठितवन्तः गच्छति गमिष्यति इत्यादिकं पठितवन्तः न अतः इतः एव आरम्भः करणीयः आसीत् न शैत्यम् अस्ति अतः स्वेदकं धरति रुग्णता अस्ति अतः औषधं खादति संशयः अस्ति अतः प्रश्नं पृच्छति परीक्षा अस्ति अतः अध्ययनं करोति अर्थं न जानाति अतः शब्दकोशं पश्यति कोरोना अस्ति अतः बहिः न गच्छति न? एकं कारणमस्ति तस्मात् किं न करोति किं करोति तदेव वक्तव्यम् अतः तत्र अतः अन्तर्जालः चलति अतः ऑनलाइन पाठयामि न एवमेव वाक्यानि भवन्तः वक्तुं शक्नुवन्ति तर्हि एकमेकं वाक्यं वदन्तु कौशिक महोदय विभुक्षकः अस्मि अतः अल्पाहारं करोमि बुभुक्षितः बुभुक्षितः अस्मि शिक्षा नायक जी अस्वस्था अस्मि अतः चिकित्सालयं गच्छामि शोभनम् यहाँ कः अस्ति शिवानी जी सः जानाति अतः वदति किं सः जानाति अतः वदति सः जानाति अतः वदति सः वाक्यं जानाति अतः वदति अस्तु अथवा सः सम्भाषणं जानाति अतः वदति किञ्चित् स्पष्टता अपि तु भवेत् ज्योति जी अमित महोदय आं महोदय चिन्तनम् अस्ति अतः चिन्तयामि चिन्तनम् अस्ति अतः चिन्तयामि चिन्तनं भवति न चिन्तनं भवति अतः चिन्तयामि अथवा चिन्ता अस्ति अतः यत्किमपि कर्तुम् इच्छति तत्र चिन्तनं भवति अस्तु रूपाली महोदय परीक्षा अस्ति अहम् अध्ययनं करोमि परीक्षा अस्ति अतः यत् मूललक्ष्यमस्ति तत्तु विस्मरन्ति न परीक्षा अस्ति अतः अध्ययनं करोमि अपराजिता महोदय ज्ञानार्जनं कर्तुम् इच्छामि अतः विद्यालयं गच्छामि ज्ञानार्जनम् इच्छामि अतः विद्यालयं गच्छामि अस्तु शोभनम् सुरभि महोदय सुरभि कुमारी सः नृत्यं जानाति अतः नृत्यं करोति कौशिक महोदय आं महोदय रुग्णः अस्मि अतः औषधं औषधम् इच्छामि औषधम् इच्छामि अस्तु धनम् अस्ति अतः दानं करोमि न भवतां पार्श्वे धनम् अस्ति तर्हि किं किं करिष्यन्ति दानं करिष्यन्ति साहाय्यं करिष्यन्ति किमपि वस्तूनि क्रेष्यन्ति न इतोपि किं किं कर्तुम् इच्छन्ति द्वितीयम् अत्र समूहे केचन उक्तवन्तः यत् अहम् आगच्छामि द्वितीय तत्र केचन तत्र सहैव द्वौ जनौ भवतः नाम अत्र मम पार्श्वे विवरणं न भवति अत्र
भवन्तः यदि यूट्यूब् माध्यमेन द्रक्ष्यन्ति तर्हि अत्र यदा भवतां नाम गूगल् मीट् इति दृश्यते तदा तत्र एवं भवति ट्रैकिंग स्टार्टेड न क्लिक टू जनरेट रिपोर्ट ऑनलाइन माध्यमेन अत्र भवति सर्वेषाम् उपस्थितिः तदा एव कस्मादपि कारणात् भवति यथा मध्ये बाधा आगच्छति अन्तर्जालीया न सुरक्षितं न कर्तुं शक्नोमि तदा एव अन्तः कः कति निमेषं यावत् न आसीत् तदपि विवरणं भवति अतः कोऽपि एवं न वदेत् यत् अहम् आसं प्रतिदिनम् आगच्छामि मध्ये कस्मादपि एक द्विदिनं यावत् न आगतवान् यदि प्रमाणपत्राय एकदिनम् अथवा एकदिनम् अपि यदि अवशिष्टं भवति चेत् अहं कर्तुं शक्नोमि एकदिवसं योजयितुं शक्नोमि किन्तु न आगच्छन्ति एकदिनम् आगच्छन्ति तदा इच्छन्ति यत् अहं प्रमाणपत्राय नाम प्रेषयामि तर्हि अहं तु न करोमि तथा अतः द्वितीयं प्रमाणपत्रं प्राप्स्यन्ति तथापि लाभः नास्ति कोऽपि यावत्पर्यन्तं वक्तुं न शक्नुवन्ति अतः मुखे भाषा स्यात् तदर्थं प्रयासं कुर्वन्तु प्रतिदिनम् आगच्छन्तु कस्मादपि कारणात् भवति यत् अस्मिन् दिवसे नागन्तुं शक्नोमि एक दिवसपर्यन्तं चलति 20 दिवसपर्यन्तम् अस्ति 20 दिनानां कक्षा तर्हि प्रयासं कुर्वन्तु यत् प्रतिदिनम् आगच्छन्तु तर्हि कः कः वदिष्यति धनम् अस्ति अतः दानं करोमि साहाय्यं करोमि कौशिक त्रिवेदी महोदय आं महोदय द्विचक्रिका अस्ति अतः बहिर्भ्रमणं करोमि अन्ये पूजा जी बुभुक्षा अस्ति अतः अहं भोजनं करोमि सीमा गौतम महोदय महोदय धनमस्ति अतः मम स्वमित्रस्य साहाय्यं करोमि तत्र स्वमित्रस्य साहाय्यं करोमि अमित शर्मा महोदय रूपाली महोदय छात्रः अस्ति अहं पाठयामि छात्रः अस्ति अतः न अतः तु विस्मृतवती भवति न अस्तु तर्हि वयम् अग्रे चलामः ज्वरः अस्ति अतः किं किं करिष्यन्ति यथा औषधं स्वीकरिष्यन्ति न यदा ज्वरः आगच्छति तदा किं किं कुर्वन्ति इति वदन्तु भवन्तः वदतु नीलाक्षी जी ज्वरः अस्ति तर्हि किं करिष्यति किम् औषधं तु अत्र अभवत् द्वितीयं किं करिष्यति भवत्याः ध्वनिः न आगच्छति इदानीं मम अन्तर्जालीय समस्या अथवा भवत्याः शिक्षा नायक जी ज्वरः अस्ति अतः अहं सुप्तामि शयनं करोमि शयनं करोमि अस्तु
पूजा सियोल जी किं करिष्यति भवती? औषधालयं गच्छामि। सम्यक्। सीमा गौतम महोदय। ज्वरः अस्ति अतः अहं बहु जलं पिबामि। बहु जलं पिबति। अस्तु। रूपाली महोदय भवती किं करिष्यति? अतः औषधं ददामि। ज्वरः अस्ति अतः औषधं ददामि। आवश्यकं नास्ति यत् स्वयमेव ज्वरपीडितः भवेत् न, अतः औषधं स्वीकरोमि, औषधं ददामि अपि। सम्यक्। ज्वरः अस्ति अतः उष्णजलं पिबामि न। एवं प्रकारेण भवन्तः अपि वाक्यानि उक्तवन्तः। अग्रे चलामः। अत्र पश्यन्तु, बुभुक्षा अस्ति अतः फलं स्वीकरोमि। वस्त्रं मलिनम् अस्ति अतः क्षालयति। अतः रजकः वस्त्रं क्षालयति अथवा माता वस्त्रं क्षालयति। परीक्षा समीपे अस्ति अतः अध्ययनं करोति न। तर्हि एकमेकं वाक्यं वदन्तु। अपराजिता जी। वृष्टिः अस्ति अतः छत्रं धरति। शिवानी जी। प्रदूषणम् अस्ति अतः श्वासरोगः भवति। श्वासरोगः भविष्यति। श्वासरोगः भवति। तो भविष्यति इति समीचीनमस्ति। अग्रे सर्वज्ञा महोदय। ज्वरः अस्ति अतः औषधं खादामि। शुभ अथिया जी। दुर्भिक्षा अस्ति अतः भोजनं करोमि। सम्यक्। सिद्धि तांबड़े महोदय। सिद्धि महोदय। सुरभि महोदय। सुरभि कुमारी। अवकाशः अस्ति अतः अटनं अटनम् इत्युक्ते टहलना। अतः अटनं करोमि। उमाजी पाटिल। विवाह अस्ति अतः आह्वानं करोमि। विजय दुबे। ये दुबे जी वदतु। रूपाली महोदय। अस्ति अतः संस्कृतं पठामि। शिक्षा नायक जी। शीतकालः अस्ति अतः उष्णवस्त्रं धारयामि। उष्णवस्त्रं धारयामि। सम्यक्, उत्तमं। पूजा सियोल जी। संस्कृत अल्पज्ञानम् अस्ति अतः अहं कक्षां करोमि। किं उक्तवती, पुनः वदतु। संस्कृत अल्पज्ञानम् अस्ति अतः अहं कक्षां करोमि। अस्तु, सम्यक्, शोभनम्। अग्रे चलामः। सिंहः। किं सिंहः नदीतीरे वसति? किं सिंहः गृहं वसति? किं सिंहः वाटिकायां वसति? सिंहः वाटिकायां न वसति न। तर्हि सिंहः कुत्र वसति?
सिंहः वने वसति न वने वसति वने वसति तर्हि सिंहः किं सिंहः वने वसति आम् न नाम सिंहः वने एव वसति न तु नदी तीरे वसति न गृहे वसति न वाटिकायां वसति कुत्र वसति वने एव एव वसति वाक्यानि पश्यामः वयं यथा मीनः जले एव निवसति न एवमेव वाक्यानि सन्ति भवन्तः वाक्यानि वदन्तु कः कुत्र यथा विष्णुः वैकुण्ठे एव निवसति शिवः अथवा शङ्करः कैलासे एव निवसति ब्रह्माजी पद्मे एव निवसति पंकजे न इतोपि कः कुत्र वसति निवसति एव न नाम निश्चयः यत्र भवति न यथा मोहनः जलम् एव पिबति अथवा रामः धनुषम् एव धारयति न एवमेव एव अमित शर्मा महोदय आं महोदय ये अत्र सन्ति यानि वाक्यानि वदामि वा नूतनं वाक्यं वदामि यथा इच्छा भवतः एव निवसति अस्तु शिक्षा नायक जी ईश्वरः मन्दिरे एव वसति। ईश्वरः मन्दिरे एव वसति शोभनं पूजा सियोल जी संस्कृतम् एव वदति अस्तु सम्यक् ज्योति पांडे जी स्वर्गलोके एव निवसति। किम् देवता स्वर्गलोके एव निवसति। देवताः वदति चेत् तदा तु निवसन्ति न देवताः स्वर्गलोके एव निवसन्ति न देवता कस्मिन् लिङ्गे अस्ति जानन्ति देवता भवति स्त्रीलिंगे यथा वाग् देवता वाणी की देवता सरस्वती देवः इति पुल्लिंगे भवति देवता स्त्रीलिंगे अस्ति जानन्तु देवता कस्मिन् लिंगे न तर्हि कोऽपि वदति आप तो देवता हैं तर्हि देवता नास्ति देवः अस्ति न देवता तु स्त्रीलिंगे एव भवति वाग् देवता अत्र साहित्ये प्रयोगः अपि मिलति वाग्देवता कुत्रचित् कस्मिंश्चित् साहित्यग्रन्थे अस्ति इदानीं मम स्मरणे न आगच्छति तत्र वाग्देवता इति किम् कस्मिन् ग्रन्थे ऋग्वेद में वेदे तु यदस्ति अस्त्येव लौकिकसाहित्ये न नाम कस्मिंश्चित् काव्यग्रन्थे अथवा कुत्रचित् अहं पठितवान् अस्मि किन्तु इदानीं स्मरणे न आगच्छति तत्र वाग्देवतायाः अर्चना कृता अस्ति नाम सरस्वती देव्याः वाग्देवता वाणी की देवता देवता स्त्रीलिंगे कौशिक महोदय भक्तः और
ईश्वरस्य हृदये एव वसति। भक्तः ईश्वरस्य हृदये एव वसति। शोभनम्, उत्तमं वाक्यम्। नीलाक्षी जी, नीलाक्षी जी, शिवानी तिवारी जी, भवन्तः वाक्यानि न वदन्ति, एतस्मात् अहं बहु शनैः शनैः चलामि, किन्तु एतस्मात् कारणात् अन्येषां हानिः भवति, ये पठितुं कामः। वदतु वाक्यं। रामः दुर्जनम् एव वधं करोति। दुर्जनानाम् एव वधं करोति, न अथवा हनति। दुर्जनान् एव हनति। अस्तु, सम्यक्। अग्रे चलामः। निश्चयार्थः, यत्र पश्यन्तु, निश्चयः कथं भवति परिवर्तितम् एतस्य अर्थः। यत्र कुत्रापि एतस्य प्रयोगः भवितुं शक्नोति। पश्यन्तु, बालः प्रातः आसन्दे उपविश्य दुग्धं पिबति एव, नाम खादति न किमपि, पिबति एव, केवलं पिबति। बालः प्रातः आसन्दे उपविश्य दुग्धम् एव पिबति। पिबति किन्तु किं पिबति? दुग्धम् एव, नाम निश्चयः कुत्र अस्ति? दुग्धे। अनन्तरम् अस्ति द्वितीयं वाक्यं, बालः प्रातः आसन्दे उपविश्य एव। कथं दुग्धं पिबति? उपविश्य एव। कुत्रचित् उपविश्य एव पिबति दुग्धं। दुग्धं पिबति इत्यस्मिन् तावत् निश्चयः न, यावत् उपविश्य एव। तर्हि बालः प्रातः आसन्दे एव, कुत्र? आसन्दे एव। आसन्दे एव उपविश्य दुग्धं पिबति। उपविश्य दुग्धं पिबति इत्यस्मिन् तथा तावत् निश्चयस्य आवश्यकता न। यत्र आसन्दे एव, आसन्दः नास्ति चेत् दुग्धं न पिबति। बालः प्रातः आसन्दे एव उपविश्य दुग्धं पिबति। अग्रिममस्ति, बालः प्रातः एव, नाम न तु मध्याह्ने, सायङ्काले, न रात्रौ, प्रातः एव। बालः प्रातः एव आसन्दे उपविश्य दुग्धं। अन्तिमं वाक्यमस्ति, बालः एव, न तु युवा न वृद्धाः, केवलं बालः एव प्रातः आसन्दे उपविश्य दुग्धं पिबति। पश्यन्तु, एव इति अव्ययस्य स्थानभेदात् अर्थपरिवर्तनं कीदृशं जातं, कीदृशम् अभवत्, तद्भवन्तः द्रष्टुं शक्नुवन्ति। यदि तर्हि, यदि औषधं स्वीकरिष्यति तर्हि स्वस्थः भविष्यति। यदि प्रवासं करिष्यति तर्हि अनुभवं प्राप्स्यसि। अत्र अस्ति यदि अभ्यासं करोति तर्हि ज्ञानं प्राप्स्यति। एवमेव भवन्तः वाक्यं निर्मान्तु। तर्हि सर्वप्रथमं वदतु, कः वदन् आसीत्? विजय जी। पूजा सियोल जी। यदि कक्षां करिष्यामि तर्हि उत्तीर्णा भविष्यामि। प्रवीण महोदय। यदि प्रवासः करोमि, प्रवासं करोमि, नाम प्रवासं, आम्, यदि प्रवासं तत्र अस्ति भवति, भवति अग्रे अस्ति अथवा भवति न, तदा प्रातिपदिकमेव। एवं न भवति चेत् द्वितीया विभक्तौ भवति। तर्हि यदि प्रवासः भवति तर्हि अनुभवः भविष्यति न, एवम्। अथवा यदि प्रवासं
करिष्यामि अथवा करिष्यति तर्हि अनुभवं प्राप्स्यति। आम्। शिक्षा नायक जी। यदि प्रकाशं भवति तर्हि पठामि। यदि प्रकाशः यदि प्रकाशः हम्म, यदि प्रकाशः भवति तर्हि अहं पठामि। अथवा यदि दीपः ज्वलति तर्हि पठामि। सीमा गौतम जी। महोदय, यदि ईन्धनं भवति तर्हि यानं चलति। वा ईन्धनम् अस्ति तर्हि यानं चलति। रूपाली महोदय। यदि धनम् अस्ति तर्हि उद्योगं करोमि। शिवानी जी। यदि परिश्रमं करोतु तर्हि सफलं भवतु। यदि परिश्रमं करोति न तर्हि सफलः भविष्यति। आज्ञावाचक यदि परिश्रमं करोतु तर्हि तत्र यदि तर्हि मन्ये इत्यस्य आवश्यकता न भवति। परिश्रमं करोतु अन्यथा एवं किमपि भिन्नं तत्र यदि तु न भविष्यति अस्मिन् वाक्ये। यदि परिश्रमं करोतु, यदि परिश्रम करोगे तो तदा भविष्यत्काले एवं भवति, एवं न भविष्यति। लोट् लकारे तत्र भवति परिश्रमं करोतु अन्यथा अथवा अन्यं किमपि। यदि परिश्रमं न करिष्यति चेत् तत्र लोट् लकारे न भविष्यति। नीलाक्षी जी। आं महोदय, यदि धनं भविष्यति तर्हि पुस्तकानि क्रेष्यामि। धनं भविष्यति तर्हि पुस्तकानि क्रेष्यामि। शोभनम्। रूपाली महोदय। यदि ज्वरः अस्ति तर्हि औषधं पिबामि। अस्तु। अपराजिता महोदय। यदि आपणं गच्छामि तर्हि फलं क्रेष्यामि। कौशिक त्रिवेदी महोदय। यदि ज्ञानं प्राप्तं करिष्यति तर्हि मुक्तिर्भविष्यति। ज्ञानं प्राप्स्यति तर्हि मुक्तः भविष्यति, मुक्तिं प्राप्स्यति। ज्योति पांडे जी। पठामि तर्हि आनन्दं प्राप्नोमि। तर्हि एवमेव अत्र वाक्यानि दत्तानि सन्ति। प्रवीण त्रिवेदी महोदय अन्तिमरूपेण वदति अन्तिमं वाक्यं। यदि शैत्यम् अस्ति तर्हि वेदिकं धारयामि। धारयामि। सम्यक्, उत्तमम्। अग्रे चलामः। यत् सुभाष चंद्र बोसः उक्तवान् यत् तुम मुझे खून दो मैं तुम्हें आजादी दूंगा, अथवा त्वं मह्यं रुधिरं यच्छ अहं तुभ्यं स्वतन्त्रतां दास्यामि, स्वतन्त्रतां प्रत्यर्पयिष्यामि। लाल बहादुर शास्त्री महोदयः उक्तवान् यत् जय जवान जय किसान। रामः उक्तवान् यत् जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। कः किम् उक्तवान् एवं वदन्तु। ये पराजिता महोदय। अथवा
भ्राता किम् उक्तवान्, माता किम् उक्तवती, पिता किम् उक्तवान् न? पिता उक्तवान् यत् सम्यक् पठतु, माता उक्तवती यत् गृहकार्यं करोतु अथवा भोजनं निर्मातु अथवा भोजनं करोतु। एवं प्रकारेण वाक्यानि वक्तुं शक्नुवन्ति। पूजा सियोल जी। माता उक्तवती यत् पठतु स च अहं पाठयामि। एवं सम्यक्। इदानीं सम्यक् वदति, माता सम्यक् उक्तवती। अमित शर्मा जी। आं महोदय, महर्षि दयानन्दः उक्तवान् यत् वेदों की ओर लौटो। अस्तु। सीमा गौतम महोदय। महोदय, प्रधानमंत्री नरेंद्र मोदी महोदय उक्तवान् यत् सबका साथ सबका विकास। अस्तु। शिक्षा नायक जी। माता उक्तवान् यत् माता परिश्रमं करोतु। उक्तवती। माता उक्तवती यत् परिश्रमं करोतु। सम्यक्। विजय दुबे जी। अच्छा, भवान् बहिः अस्ति। अस्तु अस्तु, भ्रमतु। शिवानी जी। अस्तु, भवान् म्यूट् एव भवतु। रामचरितमानसं करोतु उक्तवान् आसीत्। शिवानी तिवारी जी। कौशिक त्रिवेदी महोदय। आं महोदय, गुरुः उक्तवान्, गुरुः यत् गुरुः आज्ञाः पालनं करोतु। भवता कृते तु एवं वाक्यम्। अरे कहना क्या चाहते हैं ना? गुरुः उक्तवान् यत् न मध्ये भवान् तु वारं वारं एवं कृतवान्। तर्हि गुरुः किम् उक्तवान्? गुरुः उक्तवान्, गुरुः आज्ञाः पालनं करोतु। गुरुः उक्तवान् यत् गुरोः आज्ञापालनं करोतु। करोतु। आमां सत्यं सत्यम्। अथवा तत्र रघुवंशे सूक्तिः अपि अस्ति। विचारणीया। आज्ञा मम अनभ्यासे विषं शास्त्रम्। तथैव मम गुरुवाज्ञा पालनीया। न तत्र नाम भवति आज्ञा ह्यविचारणीया। गुरोः आज्ञा एवं किमपि अस्ति यत् साक्षात् न गच्छति, तत्र लिखितं भवति। अर्थात् नाम अविचारणीया भवति गुरोः आज्ञा न। मुझे एकस्मिन् स्थाने लिखितमासीत् गुरो आज्ञा पालनीया। आज्ञा तत्र लिखितं भवति आज्ञा गुरूणां ह्यविचारणीया इति सूक्तिः अस्ति। अहमपि पठितवान्, गुरु आज्ञा पालनीया। तु तत्र नाम एवमेव अनुवादं कृत्वा सर्वत्र लभ्यते। सूक्तिः अस्ति कस्यचित् ग्रन्थस्य, आज्ञा गुरूणां ह्यविचारणीया। इत्युक्ते गुरोः आज्ञा नाम अविचारणीया भवति। मन्ये तदस्ति रघुवंशे, रघुवंशमहाकाव्ये भवतु। तर्हि कः किम् उक्तवान् अन्ये वदन्तु शीघ्रं शीघ्रम्, अथवा ज्ञातवन्तः चेत् अहम् अग्रे चलामि। अपराजिता। महाकवि कालिदासः उक्तवान् यत् प्रियेषु सौभाग्यफलानि चारुत। आम्, शोभनम्। अपराजिता सिंह जी। कालिदासः उक्तवान् यत् वागर्थावयव सम्पत्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ।
शोभनम् सुरभि कुमारी महोदय गुरुः उक्तवान् यत् विद्याधनं सर्वधनप्रधानम्। विद्याधनं सर्वधनं प्रधानम् रूपाली महोदय शिक्षकः उक्तवान् यत् संस्कृतं स्पष्टं वदतु। स्पष्टं संस्कृतं वदतु सम्यक्। यथा तथा यथा तेन्दुलकरः क्रीडति तथा अहं न क्रीडामि यथा पीटी उषा धावति तथा राकेशः न धावति यथा अग्रे पश्यन्तु यथा शिक्षकः पाठयति तथा छात्रः न पाठयति यथा लता मंगेशकरः गायति तथा अन्यः कोऽपि न गायति अधुना अत्र वाक्यानि सन्ति भवन्तः शीघ्रं शीघ्रं वाक्यानि वदन्तु प्रवीण त्रिवेदी महोदय आम् स्वामी विवेकानन्द उक्तवान् यत् तिष्ठतः जाग्रत प्राप्य वरान् निबोधत। भवान् इदानीं पृष्ठे एव अस्ति भवतः गाडी यानं तु पैसेंजर् यानम् अभवत् वयम् अग्रे स्मः यथा तथा ओहो हाँ शिक्षा नायक जी यथा कालिदासः काव्यं रचितवान् तथा अन्ये कोऽपि न रचितवान्। तथा अन्यः कोऽपि न रचितवान् शोभनम् उत्तमम् अपराजिता सिंह जी यथा पत्रकारः वार्ता लिखति तथा अहं न लिखामि। वार्तां लिखति यथा पत्रकारः वार्तां लिखति तथा अहं न लिखामि अस्तु कौशिक त्रिवेदी महोदय यथा राजा तथा प्रजा शोभनम् पूजा सियोल जी यथा महोदय वाक्यं वदति तथा अहं न वदामि। शोभनम् अमित शर्मा जी यथा मम माता पाच्यते तथा मम भार्या न पाच्यते। सम्यक् प्रवीण त्रिवेदी महोदय न भवान् कथं सा अहं न वदामि। सीमा गौतम महोदय सम्यक् यथा अहं योगासनं करोमि तथा कोऽपि न करोति। सम्यक् बहुत बहुत सम्यक् योगासनं करोति रूपाली महोदय यथा पूजा न करोमि तथा शान्ति न प्राप्नोमि। तत्र भवति यावत् पूजां न करोमि तावत् शान्तिं न प्राप्नोमि यथा तथा तत्र तु यावत् तावत् भविष्यति कौशिक त्रिवेदी महोदय यथा प्रधानमन्त्री भविष्यामि अहं न तथा न कोऽपि न भवितुं शक्नोषि। न वाक्यं समीचीनम् एवं वक्तुं शक्नुवन्ति यथा प्रधानमन्त्री नरेन्द्र मोदी महोदय अस्ति तथा अहं भविष्यामि शुभ अथिया महोदय यथा देवदत्तः तथा विष्णुदत्तः अस्ति। अग्रे चलामः वयं स्म भिक्षुकः याचते स्म यत्र यदि वर्तमानकाले स्म इत्यस्य प्रयोगः कुर्मः तदा भूतकालस्य नाम भूतकालवत् प्रयोगः भवति यथा भवन्तः पूर्वं लङ्लकारस्य ये पठितवन्तः अभवत् अथवा पठितवान् न तथैव अत्र भवति हसितवान् अथवा हसितवती स्थाने हसति स्म गायति स्म पठति स्म लिखति स्म वदति स्म याचते स्म स्मरति स्म स्म इत्यस्य अद्यस्य यदा प्रयोगः भवति तत्र भवति भूतकालः भिक्षुकः याचते स्म भारवाहकः भारं वहति स्म
छात्रः अटति स्म, शिक्षकः भाषते स्म, सेवकाः सहन्ते स्म, वृद्धः अटति स्म, दाता ददाति स्म। ज्ञातवन्तः? नाम वर्तमानकाले वाक्यं प्रयोगं यदा वाक्यप्रयोगं कुर्वन्ति तस्मिन् स्म इत्यस्य प्रयोगः भवति, तदा भवति भूतकालवत् प्रयोगः। यथा अहं वदामि स्म, अहम् उक्तवान् स्थाने अहं वदामि स्म, शिक्षकः पाठयति स्म, कौशिक महोदयः वदति स्म। कौशिक महोदय वाक्यम्। एकस्मिन् ग्रामे एकः विदूषकः हास्यं करोति स्म। उत्तमं। प्रवीण त्रिवेदी महोदय। अहं पठामि स्म। शोभनं। रूपाली महोदय। पिता भाष्यते स्म। शिक्षा नायक जी। पाचकः पचति स्म। पूजा जी। बालकः जल्पति स्म। शिवानी जी। अहं पठामि स्म। राजिता जी। माता भोजनं पचति स्म। ज्योति पांडे जी। मदन काप्रे महोदय। भिक्षुकः अटन्ति स्म। भिक्षुकः अटति स्म। एकः एव अस्ति न? स्म। प्रिया भारती जी। सर्वज्ञा महोदय। अहं गच्छामि स्म। अस्मा अत्र आ इति नास्ति। यथा वदन्ति स्कूल, तर्हि स्कूल न भवति, अत्र तत्र इकारः न भवति, स्कूल भवति न, स्कूल। तर्हि अत्र अस्म नास्ति, अस्म। ददाति अस्म, नयति अस्म, अस्म नास्ति, स्म स्म स्म। अतः एवं प्रकारेण उच्चारणं कुर्वन्तु। ते चलामः। एका कथा अस्ति, तत्र वयम् अपि कथायाः इदानीं कथां वयं पठामः। तर्हि एकमेकं वाक्यम् एकः एकः वदतु। अमित जी। आं महोदय। महोदय पूर्वं वाक्य तो भूतकाले आसीत् मोहनबाला आसीत्। अग्रे सः जनकेन सह आपणं गच्छति स्म। शिवानी जी। सः चाकलेहः इच्छति स्म। रूपाली महोदय। जनकः चाकलेहं न दापयति स्म। शिक्षा नायक जी। मोहनः रोदनं करोति स्म। कौशिक त्रिवेदी महोदय। चाकलेहं न खादतु दन्ते टीकाः भवति। कीटाः भवन्ति। किन्तु महोदय मध्ये अवशिष्टः जनकः वदति। आम् जनकः वदति। जनकः वदति स्म चाकलेहं न खादतु दन्ते टीकाः भवति किन्तु टीकाः न महोदय, टीकाः न, कीटाः। कीटाः, टीकाः इति न। अस्तु चलतु। अपराजिता जी। किन्तु पुत्रः न शृणोति स्म। स्म।
सीमा गौतम महोदय। कः ताडयति स्म। शोभनम। प्रिया भारती जी। शुभ अथिया महोदय। उमा जी पाटिल। अमित जी। हम्म पुत्रः रोदनं कुर्वन् गृहं गच्छति स्म। शोभनम। अमित शर्मा जी। अम्बां वदति स्म। रूपाली महोदय। जनकः चाकलेहं न ददाति स्म। अवशिष्टा अन्नु अंजलि महोदय। चलतु अहमपि एकमपि वाक्यं न उक्तवान् न एकं वाक्यम् अहं वदामि। मां ताडयति स्म। मां ताडयति स्म। प्रधानमन्त्री छात्रस्य कृते पुरस्कारं ददाति। कृते छात्रस्य कृते। जननी भिक्षुकस्य कृते अन्नं ददाति। गुरुः शिष्यस्य कृते आशीर्वादं ददाति। नाम यत्र कृते इति भवति तत्र षष्ठी विभक्ति अनन्तरं कृते इति भवति, तदा चतुर्थी विभक्तिवत् प्रयोगः भवति। यथा शिष्याय तथैव शिष्यस्य कृते। तर्हि शिष्यः शिष्यस्य कृते। भवन्तः परिवर्त्य वदन्तु। छात्रः छात्रस्य कृते। गायकः आचार्यः आचार्यस्य कृते। शिक्षकः शिक्षकस्य कृते। तन्त्रज्ञः तन्त्रज्ञस्य कृते। सुरेशः सुरेशस्य कृते। सूर्यः सूर्यस्य कृते। जनकः जनकस्य कृते। रामचन्द्रः। तर्हि एवमेव अस्ति। तर्हि भवन्तः एकम् एकं वाक्यं वदन्तु। यथा शिक्षकः छात्रस्य कृते चाकलेहं ददाति। पुत्रः जनकस्य कृते वस्त्रं ददाति। न कः कस्य कृते किं ददाति इति वदन्तु। न कौशिक त्रिवेदी महोदय। अर्जुनः कृष्णः अर्जुनस्य कृते उपदेशं ददाति। शोभनम् उत्तमं। सीमा गौतम महोदय। अहं स्वपरिवारस्य कृते भोजनं पचामि। ज्योति जी। अपराजिता। सः चोरस्य कृते दण्डं ददाति। कः? चोरस्य कृते पुलिसः न, दण्डं आरक्षकः। आरक्षकः। न जाने किमर्थं ध्वनिः सङ्गणकस्य ध्वनिः आगच्छति वा मम शिरो वेदना भवति तस्मात् ध्वनिः न्यूनं शृणोमि न। अस्तु। पूजा सियोल जी। अहं मातुः कृते शाटिकां ददामि। सम्यक्। मातुः कृते। शिक्षा नायक जी। अहं मित्रस्य कृते लेखनीं ददामि। प्रवीण त्रिवेदी महोदय। अहं ब्राह्मणस्य कृते मोदकं ददामि। ब्राह्मणस्य कृते दास्यति। अमित शर्मा जी। चिकित्सकः रुग्णस्य कृते औषधं ददाति। रूपाली जी।
छात्रः शिक्षकस्य कृते दक्षिणां ददाति। सम्यक्। तर्हि अत्र एवमेव भवन्तः कृते इत्यस्य वाक्यानि वक्तुं शक्नुवन्ति न? PDF अद्य अहं प्रेषयिष्यामि, भवन्तः तेन आधारेण पठन्तु न? अग्रे मित्रं मित्रस्य कृते उपहारं ददाति। नाम नपुंसकलिङ्गेऽपि पुल्लिङ्गवत् एव रूपं चलति तृतीयतः आरभ्य। एतस्मात् मित्रं मित्रस्य षष्ठीविभक्तौ तथैव भवति न? मित्रं मित्रस्य कृते उपहारं ददाति। भवनं भवनस्य कृते भवनं भवनस्य कृते कृते पठनं पठनस्य कृते चित्रं चित्रस्य कृते वस्त्रं वस्त्रस्य कृते यन्त्रं यन्त्रस्य कृते धावनं भावनस्य कृते सङ्गणकं संगणकस्य कृते प्रवचनं वचनस्य कृते। वाक्यं पश्यामः। अहं मित्रं कृते द्विचक्रिकां ददामि। अहं मित्रस्य कृते द्विचक्रिकां ददामि। यत्र कृते इति भविष्यति तत्र षष्ठी विभक्तिः, नाम षष्ठी विभक्तिः अनन्तरं कृते, तदा चतुर्थी विभक्तिः भवति न? अहं मित्रस्य कृते द्विचक्रिकां ददामि। अहं मन्दिरस्य कृते मूर्तिं ददामि न? एवमेव भवन्तः अत्र वाक्यानि पश्यन्तु, अनन्तरं शीघ्रं वदन्तु, तदनन्तरमेव समापनं भविष्यति। कौशिक त्रिवेदी महोदय। आं महोदय। अहं संस्कृतस्य कृते योगदानं ददामि। योगदानं ददामि अथवा योगदानं करोमि। अस्तु, प्रवीण त्रिवेदी महोदय। अहं तस्य कृते औषधं ददामि। अस्तु, अमित शर्मा महोदय। अहं संस्कृतस्य कृते जीवनं ददामि। अपराजिता महोदय। अहं जनकस्य कृते आसन्दं ददामि। सम्यक्। रूपाली महोदय। अहं मित्रस्य कृते रसगोलं पचामि। रसगोलकम्। शिक्षा नायक जी। अहं गृहस्य कृते समयं ददामि। पूजा सियोल जी। अहं स्वस्य कृते संस्कृतं वदामि। शिक्षिका शिक्षिकायाः, छात्रः शिक्षिकायाः कृते फलं ददाति। कुलपतिः छात्रायाः कृते प्रमाणपत्रं ददाति। संचालिका अध्यापिकायाः कृते उपायनं ददाति। तर्हि रूपा रूपायाः कृते, बालिका बालिकायाः कृते धाविका कृते गायिका गायिकायाः कृते छात्रा छात्रायाः कृते अनुजा। अनुजायाः कृते। वाक्यं पश्यन्तु। भवती बालिकायाः कृते क्रीडनकं ददाति न? तर्हि एवमेव वाक्यानि भविष्यन्ति। प्रवीण त्रिवेदी महोदय। अहं मातायाः कृते माता इति भवति ऋकारान्त, मातृ। तर्हि मातुः, मातुः कृते। मातुः कृते ददामि। सम्यक्। अमित शर्मा जी। हाँ महोदय। वाक्यं। अहं विद्यायाः कृते अध्ययनं करोमि न? अस्तु, पूजा सियोल जी। अहं भगिन्याः कृते कङ्कणं ददामि। अपराजिता सिंह जी। सम्यक्। भवती गायिकायाः कृते पुरस्कारं ददाति।
सीमा गौतम महोदय। भवती धाविकायाः कृते पदकं ददाति। कौशिक त्रिवेदी महोदय। अहं गायिकाः कृते गायिकायाः गायिकायाः कृते गीतं गायामि। सम्यक्। रूपाली महोदय। गायिका सर्वेषां कृते गीतं गायति, भवान् गायिकायाः कृते गीतं गायति। ओ शोभनम्। उत्तमं अहं चिन्तनम्। नायिकायाः कृते मालां ददामि। सम्यक्। शिक्षा महोदय। रामः सीतायाः कृते पुष्पं ददाति। तर्हि एवमेव किञ्चित् यत् अवशिष्टम् अस्ति श्वः भविष्यति। तर्हि शान्तिमन्त्रम् उक्त्वा वयं विरमामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। धन्यवादः। पुनर्मिलामः। नमो नमः। नमो नमः। नमो नमः। नमो नमः। शुभरात्रि। रात्रिः तु हाँ, शनिवासरे तु कक्षा भवति एव। लेकिन सर 8 बजे की भविष्यति। हाँ, तर्हि अष्टवादने अस्ति चेत् अष्टवादने भविष्यति। और 7 बजे की 7 बजे की 7 बजे। दोनों